गवां निःश्वसितं वेदाः सषडङ्गपदक्रमाः। शिक्षा व्याकरणं छन्दो निरुक्तं ज्योतिषं तथा एतासाम् अग्रशृङ्गेषु इन्द्राविष्णू स्वयं स्थितौ। शिरो ब्रह्मा गुरुस्कन्धे ललाटे वृषभध्वजः कर्णयोरश्विनौ देवौ चक्षुषोः शशिभास्करौ। दन्तेषु मरुतो देवाः जिह्वायां च सरस्वती कण्ठे च वरुणो देवो हृदये हव्यवाहनः।